अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्गीताभाष्ये पंचमः अध्यायः। यत्र च अर्जुनः ज्ञानयोग कर्मयोगयोः मध्ये किं श्रेयः तत् मे ब्रूहि इति अपृच्छत्। तदानीं च उभावपि निःश्रेयसकरौ, परन्तु तयोः कर्मसन्न्यासात् कर्मयोगः विशिष्यते। एकत्र कर्मणां सन्न्यासः उच्यते, अपरत्र कर्मयोगः उच्यते। अनयोर्मध्ये कर्मसन्न्यासरूपज्ञानयोगः श्रेयः अथवा कर्मयोगः श्रेयः इति प्रश्नः आसीत्। प्रत्युत्तररूपेण सदैव अकथयत्, उभावपि निःश्रेयसकरौ, ज्ञानयोगः एवञ्च कर्मयोगः, उभावपि श्रेयो मार्गरूपौ। चेतनस्य मार्गम् अनुसृत्य विद्यमानस्य अभिवृद्धिप्रदं मार्गद्वयमपि, परन्तु तयोर्मध्ये कर्मसन्न्यासात् कर्मयोगः विशिष्यते इति स्पष्टरूपेण उक्त्वा कुतः कर्मयोगः एव श्रेयः इति सन्दिहानं तम् अर्जुनमेव आलोक्य पुनरपि वक्ति, ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति, निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। तत्र भाष्यं, यः कर्मयोगी तदन्तर्गत आत्मानुभवतृप्तः तद्व्यतिरिक्तं किमपि न काङ्क्षति, तत एव किमपि न द्वेष्टि, तत एव द्वन्द्वसहः सः नित्यसन्न्यासी नाम नित्यज्ञाननिष्ठः एव इति ज्ञेयः। स हि सुकरकर्मयोगनिष्ठतया सुखं बन्धात् प्रमुच्यते। यः न द्वेष्टि न काङ्क्षति सः नित्यसन्न्यासी ज्ञेयः। कर्मयोगी नित्यसन्न्यासी भवति, अनुतिष्ठति कर्म नित्यनैमित्तिकप्रायश्चित्तादिकं सर्वमपि, परन्तु नित्यसन्न्यासी। कथं नित्यसन्न्यासी कर्म करोति खलु इति चेत् सः न द्वेष्टि न काङ्क्षति, अतः नित्यसन्न्यासी। यदि द्वेष्टि आशापाशशतैः बद्धः भवति तदानीं तु सः नित्यसन्न्यासी न भवितुमर्हति। आकाङ्क्षादिरहितः कर्मयोगी नित्यसन्न्यासी नाम नित्यं ज्ञाने निष्ठः इत्यर्थः। किमपि न इच्छति, परमपुरुषस्य परमात्मनः नित्य
नित्यं मुखोल्लासमेव अभिकाङ्क्षति नान्यत् किमपि तदर्थमेव करोति तदपि एकम् अर्थरूपेण प्रयोजनरूपेण न भावयति तत्तादृशः सः एकरीत्या एकस्मिन् स्तरे ज्ञाने एव निष्ठः अतः सः नित्यसन्न्यासी द्वेषोऽपि नास्ति इच्छापि नास्ति अतः द्वन्द्वरहितः निर्गतः द्वन्द्वः यस्मात् सः निर्द्वन्द्वः द्वन्द्वं किमपि नास्ति शीतोष्णद्वन्द्वं वा सुखदुःखद्वन्द्वं वा किमपि नास्ति तत्कृते अतः हे महाबाहो अर्जुन त्वं कर्मयोगी भव परन्तु न इच्छया कर्मयोगी नापि च द्वेषेण कर्मयोगी कौरवाणां विषये तत्तादृशानां विषये द्वेषोऽपि मास्तु तेषां विजयेन राज्य सुख अवाप्तिरूप मोहः अपि मास्तु राज्य सुख लोभेन किम् इत्येवं रूपेण त्वया पृष्टं खलु तद् मास्तु तदस्ति चेत् तद्भोगार्थं यदि युद्धं कृत्वा तदाक्रम्य भवति तदानीं तद्भोगेन पुनः बन्धः एव भवति अतः द्वेषोऽपि मास्तु आकाङ्क्षापि मास्तु तद्वयं विहाय निर्द्वन्द्वः भूत्वा हे महाबाहो त्वं कर्म कुरुष्व युद्धम् अनुतिष्ठस्व तदानीं नित्यसन्न्यासिरूपेण विद्यमानत्वात् नित्यं ज्ञानयोगे एव विद्यमानत्वात् भगवत्प्रीत्यर्थं भगवन्मुखोल्लासार्थं भगवत्सेवारूपम् इति मत्वा इदं युद्धरूपं त्वदीयम् आश्रमविहितं वर्णविहितं च कर्म अनुतिष्ठस्व तेन त्वं बन्धात् विमुक्तः एव भवति तदपि कथं सुखं बन्धात् प्रमुच्यते बन्धात् प्रमुक्तिः अपि सुखेन भवति अनायासेन आयासः एव नास्ति यदि आशा यदि च द्वेषः तदानीं तु बन्धः भवति अन्यथा तु बन्धः एव नास्ति द्वेष सुखविशेषस्य च अभावादेव हेतोः भीष्मद्रोणादीनां तत्तादृशानां गुरुतुल्यानां विषये कृतः अपि अपराधाय न भवति अतः स्पष्टयति चिन्ता तु तत्कृते तदैव आसीत् खलु यद्यपि महारथिनः स्वगुरवः एव सम्मुखे भवन्ति तर्हि मया योद्धव्यम् उत न मित्राणि वर्तन्ते अनुजाग्रजाः एव सन्ति सर्वेपि कजिन् ब्रदर्स् एव खलु वर्तन्ते तर्हि कथम् अत एव खलु तथा पूर्णरूपेण सः तत्र विवशः आसीत् एतावत् संख्याकानां स्वसम्बन्धिनां रक्तसम्बन्धिनाम् अनुजाग्रजरूपेण विद्यमानानां गुरूणाञ्च सर्वेषाम् एतेषां द्रोणाचार्यसदृशानां ब्राह्मणानामपि हननं भवति ब्रह्महत्या खलु भवति
अतः तदानीं का गतिः? तदर्थं सः संदिग्धः पूर्णरूपेण संशयेन आक्रान्तः आसीत्। अत एव अपृच्छत्। तदानीं वदति निर्द्वन्द्वो भूत्वा आशापाशादिकं किमपि मनसि परिकल्पनं कथमपि मा कुरुष्व, मया यथा उक्तं तथा कुरुष्व। द्वेषार्थमपि मास्तु, राज्यसुखभोग इच्छयापि मास्तु। राज्यसुखभोग इच्छा भवति चेदेव खलु तदानीं भवति राज्यसुखं स्वीकृत्य अहं कथं भुनज्मि, सम्बन्धिनः एव न सन्ति, तर्हि कथं भोगः भवति? सह भोगः एव खलु भोगः। अकेला अकेला खाते तो क्या आनंद है? हमें अकेला खाने में आनंद नहीं होता है। हमको खाना है, दूसरे को देखना है, तब आनंद आता है। हाँ, मजा त्यारे छे ने मने मळे छे, एमने न मळे, એટલે માટે એ મને જોવે તો મજા આવે। तत्तादृश भोग विषयक लिप्सा भवति चेदेव बन्धः, अन्यथा तु नास्ति। अतः स्पष्टयति तत्र भाष्यं यः कर्मयोगी तदन्तर्गत आत्मानुभवतृप्तः। कर्मयोगी नित्यनैमित्तिकप्रायश्चित्तादिकं सर्वमपि आश्रमविहितं वर्णोचितं च निखिलमपि अनुतिष्ठति। कर्मयोगी, परन्तु तत्र अंतर्गत आत्मानुभवेन तृप्तः। किमंतर्गत? कर्मांतर्गत। कर्मणि अपि अंतर्निहितः कः इति चेत् परमपुरुषः, सः परमात्मा। तत्सेव तदाराधनरूपं। कर्मापि इच्छा परिपूरकरूपमिति न, फलप्राप्त्यर्थमिति न, अभी तो आत्मानुभवार्थम, परमात्मानुभवार्थम तत्तत्कर्मणि अंतर्गतः यः आत्मा परमात्मा परमपुरुषः तदनुभवरूपेण अनुसन्धाय योऽयं तृप्तः जीवः तत्तादृशः किमपि तद्व्यतिरिक्तं न काङ्क्षति। आत्मानुभवं विहाय अन्यत् किमपि न इच्छति। यतोहि आत्मानुभवमेव कुर्वन्, आत्मानुसन्धानमेव कुर्वन् परमपुरुष आराधनरूपमेव कर्मानुतिष्ठति। मदीयप्रत्यवाय निवृत्तिर्भवतु इत्यपि न, मत्कृते स्वर्गसुखादि अवाप्तिर्भवतु इति कृत्वापि अग्निहोत्रादिकं न अनुतिष्ठति। नैमित्तिकादिकं च कर्म किमपि तत्तत्प्रीत्यर्थम् अन्यान्यत् अवाप्त्यर्थम् इत्यपि न, परमपुरुष आराधनरूपमेव करोति, आत्मानुभवार्थमेव करोति। अतः आत्मानुभवेन क्रियमाणम् इदं निखिलमपि किमपि तद्व्यतिरिक्तं किमपि न काङ्क्षति, न काङ्क्षति। अतः द्वेषोऽपि नास्ति। यदि यत्र कामः तत्रैव पुनः द्वेषस्य अंकुरः बहिरायाति। कामः एव नास्ति चेत् द्वेषस्य प्रसक्तिरेव न भवति। कामः अस्ति चेत् तदनवाप्तौ, तस्य विलम्बेन अवाप्तौ पूर्णरूपेण उद्वेगः, कदाचित् प्राप्तौ विलम्बो भवति चेत् कोपः, न प्राप्तो भवति चेत् पूर्णरूपेण द्वेषः। द्वेषस्य कारणेन कदाचित् अपराधादिकमपि भवति। वक्तुमपि न शक्यते कोऽयम् अपराधः कदा भवति। मुष्टामुष्टि केशाकेशी सर्वमपि भवति, दण्डादण्डी सर्वं। तदानीं तु पुनः अपराधसहस्रमेव भवति, पुनः बन्धः एव। अतः यः न काङ्क्षति तत्कृते द्वेषो नास्ति, तत्र कार्यकारणभावः अस्ति। न काङ्क्षति चेत् न द्वेष्टि। अतः वदति न काङ्क्षति तत एव न द्वेष्टि।
इसलिए तस्मादेव कारणात् आशायाः अभावात् द्वेषोऽपि न भवति। आशापाशादिभिः पूर्णरूपेण विमुक्तः द्वेषोऽपि न भवति। तदानीं द्वन्द्वसहनयोग्यता भवति। सुखं वा यदि वा दुःखं आनन्देन अनुभवति, तत्र क्लेशः एव न भवति। आकाङ्क्षा अस्ति उष्णजलस्य प्राप्तिर्भवेदेव, गुजरात् बाय्लर् अस्ति अत्र अत एव इति चिन्ता भवति, तर्हि न लभ्यते, तर्हि शैत्यसहः न भवति सः। इतना भी हमें नहीं देंगे ये लोग, हासू छे एम छे तेम छे चालू थी जाए। यदि आशा एव नास्ति, आकांक्षा एव नास्ति, तर्हि द्वेषोऽपि नास्ति। अतः द्वन्द्वसहनसमर्थः भवति। सुखदुःख द्वन्द्वसहः, शीतोष्णादि द्वन्द्वसहः। अतः सुखेन बन्धाद् विमुक्तो भवति। तदेव वदति कथम् इति चेत्, यतोहि न द्वन्द्वसहः, अतः सन्यासी। सन्यासी इति चेत् प्रथमं किमिति चेत् तपः। सः सहनशीलः भवति। कोऽपि निन्दति चेदपि तत्कृते कोप एव न भवति। स्तुत्या अपि अत्यन्तम् उद्धृतः अपि न भवति। अतः न द्वेष्टि न काङ्क्षति। अतः सः द्वन्द्वसहत्वात् पूर्णरूपेण सन्यासी एव। स च सन्यासः कीदृशः इति चेत् नित्यसन्यासः। नित्यं सन्यासभावेन विद्यमानः, न्यासभावेन, त्यक्तभावेन, वैराग्यभूयिष्ठः, सहनशीलः, तपस्वी इत्यर्थः। अतः तत्र कारणं किमिति चेत् सः ज्ञाने निष्ठः। कीदृशज्ञाने? आत्मानुभवज्ञाने। अतः नित्यज्ञाननिष्ठः। नित्यसन्यासी एव नित्यज्ञाननिष्ठो भवितुमर्हति, अथवा नित्यज्ञाननिष्ठः एव नित्यसन्यासी भवितुमर्हति। नित्यम् आत्मानुभवज्ञाने योऽयं निःशेषेण स्थिरः, स एव नित्यं सन्न्यस्तभावेन भवितुमर्हति। नित्यं द्वन्द्वसहः भवितुमर्हति। नित्यम् आशापाशशतैः विमुक्तः भवति। समझ में आ रहा है ना? सही सुकर कर्मयोग निष्ठतया नित्यं ज्ञाने निष्ठः, आत्मानुभवे विद्यमानः, निर्द्वन्द्वः। अतः कर्मयोगः अपि तत्कृते क्लेशाय न भवति। कियद्वा कर्म यच्छन्तु, केषाञ्चित् कृते उपरिष्टात् कार्यादिकं दीयते चेदपि ते कदापि त्रस्ताः न भवन्ति। अहमहमिकया स्वीकृत्य तत् कुर्वन्ति। इतना ही क्या, और करी जैसे, हाँ कर डालेंगे। अधिकाधिकं कर्मादिक आचरणे अपि सः समर्थो भवति। तस्य योजनां करोति। केवलं सन्ध्यया तृप्तो न भवति। सन्ध्यानुष्ठानमपि करोति, नित्यतर्पणादिकमपि करोति, देव ऋषि पितृतर्पणादिकमपि करोति, ब्रह्मयज्ञादिकमनुतिष्ठति, अग्निहोत्रादिकं करोति, सर्वं व्यवस्थितपद्धत्या क्रमेण आराधनादिकमपि कुर्वन् स्वदायित्वानुगुणमपि विद्यमानं निखिलं कर्म आचरन् त्रस्तः एव न भवति, सुखे न भवति, आनन्दे न भवति।
कर्म आचरणेनापि अहंभावः अपि नास्ति। अधिकम् अनुष्ठितम् इत्यनेन किञ्चित् अहंभावरूपेणापि न भवति। अधिकादधिकम् आक्रम्य अनुतिष्ठति, त्रस्तः न भवति, योजनाबद्धं करोति, सर्वं स्वतः स्वभावेन तत्सर्वं भवति। किसी को एक दिन में एक काम ज़्यादा आ गया तो मन तो टाइम नहीं, हाँ नहीं था, ये नहीं होगा, वो डिस्टर्ब हो जाते हैं। सुबह उठते ही उसका सब निकल जाएगा। आज तो एक कार्यक्रम है, ऐसा बोल दिया तो भले संध्या भी नहीं कर पाता है वो, ऐसा ऐसा दौड़ा दौड़ी में करके। मूर्खता कहाँ तक चले जाती है ना। वो उठना वही टाइम में, परंतु सब काम करना वो कैसे होगा। अद्यमत् कृते अधिकं कार्यम् अन्यत्र अस्ति चेत् तदनुगुणं दशनिमेषात्मकं पूर्वम् उत्थानं तु भवेत्। व्यवस्थितपद्धत्या सर्वं तु भवति, अन्यथा तु क्लेशायकं भवति, न कर्तुं शक्नोति, भ्रष्टः भवति, कर्म परित्यजति। अतः स्पष्टयति आशापाश शतैः अपि परिपूर्णरूपेण निर्गतः न बद्धः, द्वेषोऽपि नास्ति, द्वन्द्वसः। अतः कर्मानुष्ठाने, निरन्तरकर्मानुष्ठानेऽपि सुखमेव, दुःखं नास्ति। उनके लिए कितना भी व्रत बोलिए वो करता ही रहेगा। कुछ लोग आप देखते हैं ना, कभी भी देखिए कोई ना कोई व्रत में ही रहते हैं, अनुष्ठान में ही रहते हैं, जप में ही रहते हैं, आराधना में ही रहते हैं, पूजा में भी रहते हैं, यज्ञ आगादि करते ही रहते हैं। थाक ही नहीं होता है, थकते नहीं है पूरा दिन। सुबह 4:30 बजे, कुछ मंदिरों में ऐसा होता है 4:30 बजे चालू हो या रात को चलता है, रात 1 बजे 2 बजे 3 बजे तक चलता है, तो भी वो थकते नहीं है, करते ही रहते हैं। कथमिति चेत् तत्कृते रतिरस्ति, आकांक्षा नास्ति, द्वेषोऽपि नास्ति, सुखेन व्यवस्थितपद्धत्या अनुतिष्ठति। अतः सुखम बंधात् प्रमुच्यते, बंधात् अत्यंतं सुखम प्रमुच्यते। किमर्थमिति चेत् कर्म अनुष्ठाने सुकरता अस्ति, क्लेशो नास्ति। कर्मानुष्ठाने यस्य कृते सुकरता नास्ति तत्कृते एव क्लेशः। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति, निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथक् बालाः प्रवदन्ति न पंडिताः, एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। सांख्ययोगौ, सांख्यम एकं सांख्यं च योगं च इति स्पष्टयति खलु। अत्र योगशब्देन कर्मयोगः, सांख्यशब्देन ज्ञानयोगः नाम कर्मसन्न्यासः इत्यर्थः। ज्ञानयोग-कर्मयोगौ फलभेदात् पृथग्भूतौ ये प्रवदन्ति ते बालाः, अनिष्पन्नज्ञानाः न पंडिता। कितना सरल वाक्य में बोल दिया, देखिए। सांख्य योगो पृथक इति ये वदन्ति ते बालाः, बालबुद्धयः इत्यर्थः।
अनिष्पन्नमतयः, मति बुद्धि में डेवलपमेंट नहीं है, इसलिए वो इतना ही सोच पाए। अनिष्पन्न ज्ञानाः न पंडिताः न तो कृत्स्नविदः। पंडिताः इति चेत् कृत्स्नविदः, न पंडिताः अकृत्स्नविदः। कर्मयोगो ज्ञानयोगम् एव साधयति। कर्मयोगः किं साधयति चेत् ज्ञानयोगमेव साधयति। ज्ञानयोगस्तु एकः आत्मावलोकनं साधयति इति तयोः फलभेदेन पृथक्त्वं वदन्तो न पंडिताः इत्यर्थः। उभयोः आत्मावलोकन एकफलयोः एकफलत्वेन एकमपि आस्थितः यत् तत् एव फलं लभते। सम्यक् एकमपि आस्थितः, एकफलयोः तयोः एकमपि आस्थितः, सम्यक् आस्थितः, सः फलं विन्दते, तदेव फलं विन्दते। ज्ञानयोगस्य फलमन्यत् कर्मयोगस्य फलमन्यत् इत्येवं रूपेण ये परं भावयन्ति मुख्यरूपेण मीमांसकाः। ते बालाः कर्म करोतु तत्फलं प्राप्नोति। किं प्राप्नोति? अग्निहोत्रं कुरुष्व स्वर्गं प्राप्नोति। भोजनं कुरुष्व तृप्तिं प्राप्नोति। भोजनकरणेन कश्चन इतोप्यतिशायितः अपरः एकः अन्तर्यामी तृप्तिर्भवति इत्याकारकं तत्त्वमेव ते न जानन्ति। तावत्पर्यन्तं तत्स्थरं गत्वा चिन्तयितुमेव न शक्नुवन्ति। स्वतः एक बार्डर डाल देते हैं, हाँ या तो हमारो काम नहीं। उपमंडूका विस्तृत ज्ञानिनः न विकसित दृष्टयः न, दृष्टि विस्तार एव नास्ति, उससे ऊपर नहीं चढ़ पाएंगे। शरीर के ऊपर आत्मा को ही नहीं समझ पाएंगे बाद में, क्योंकि संकुचित ज्ञान इतो हि अधः अधः एव गच्छन्ति, उपरि उपरि गन्तुं समर्थाः एव न भवन्ति। स्वापेक्षया अन्यं कमपि एकं परतत्वम् अंगीकर्तुमपि असमर्थाः। ईश्वरमेव नाङ्गीकुर्वन्ति खलु अन्ततो गत्वा। के एतावत् कर्तुं शक्नुवन्ति चेत् बालिशाः बालाः कियत् जानन्ति? पुरस्तात् ये वर्तन्ते तावदेव जानन्ति। ततोप्युपरिष्टात् मातरं विहाय तत्पिता इति कश्चन वर्तते इत्यपि सः बालः कथं वा जानीयात्? न जानाति। क्रमेण सा बोधयति चेदेव अवगन्तुं समर्थः, अन्यथा शिशुः नावगच्छति खलु। अवगमनेपि क्लेशो भवति। न्यूनान्यूनम् उपदश दिनानि भवन्ति। सः दादारूपेण विद्यमानः मातामहः समीपे स्यात्, वारं वारं कथयेत्, दर्शयेत्। सः अपि तादृशप्रीत्या एतस्य अवलोकनं कुर्यात्, तदानीमेव शिशुः अवजानाति मम मातामहः इति। तावत्पर्यन्तं तु नावगच्छेत्। ततोप्यग्रे पुनः अविद्यमान मातामहस्यापि पिता कश्चन वर्तते चेत् तं तु नावगच्छत्येव, नास्ति चेत् तत्र
अतः इतोप्यग्रे चिन्तयितुम् असमर्थाः बालाः यदा च बालभावेन उत्तीर्णाः भवन्ति मैण्ड् मेच्यूर् भवति तदानीमेव अवगन्तुं शक्नुवन्ति। इदानीम् इममेव गीताश्लोकम् अहं गत्वा प्रथमस्तरे विद्यमानछात्राणां कृते बोधयामि चेत् अवगमनं भवति वा? न भवति। ते बालाः, तेषां बुद्धिः तावद् विस्तृता नास्ति, कथनं सर्वम् अवगमनयोग्यमपि नास्ति, अतः ते बालाः भवन्ति। अतः ये परम् एवं रूपेण चिन्तयन्ति एतत् उभौ अपि पृथक् इति। किमिति? साङ्ख्ययोगौ द्वयमपि, ज्ञानयोगकर्मयोगौ भिन्नौ। कुतः? फलभेदात्। ज्ञानकर्मयोगेन उपलब्धिर्भवति, ज्ञानयोगेन मोक्षः भवति, आत्मानुभवः भवति। अतः उभयोः फलं भिन्नम्, अतः उभयमपि भिन्नम् इति ये अवगच्छन्ति प्रवदन्ति च तदेव प्रकर्षेण वदन्ति। यज्जानन्ति तदेव खलु कथयेयुः। अतः ते अनिष्पन्नज्ञानाः, तेषां मेच्यूरिटी नास्ति, ज्ञानं निष्पन्नं नास्ति, ज्ञाननिष्पादनं नाभूत्। बहूनां छात्राणां कृते शास्त्री प्रथमवर्षे द्वितीयवर्षे समागताः चेदपि आप जो बोलते हैं हमें समझ में ही नहीं आता है। किमर्थमिति चेत् अनिष्पन्नज्ञानाः। ये च निष्पन्नज्ञानाः भवन्ति भगवत्कृपया गङ्गायाः कृपया कदाचित्, तदानीं तु अवगमनशीलता आयाति। अतः स्पष्टयन्ति, पश्यन्तु, ते अनिष्पन्नज्ञानाः, अतः न पण्डिताः न कृत्स्नविदः इत्यर्थः। परिपूर्णं न जानन्ति इति। जानन्ति, परिपूर्णं न जानन्ति, पूर्णता नास्ति, नाम अपूर्णता। किमर्थमिति चेत् जानन्ति, अत एव कर्म कुर्वन्ति खलु। नित्यनैमित्तिकप्रायश्चित्तादिकं सर्वमपि आचार सदाचारादिकमपि अनुष्ठाय तदनुगुणत्वेन रूपेणैव तत्क्रमेणैव किञ्चिदपि इतस्ततः न भवति। कर्मणि अपि कदाचित् कश्चन लघुदोषः भवति चेदपि तत्कृते यत् प्रायश्चित्तं विहितं तदेव तत्र अनुतिष्ठति। एवं कर्मठाः तत् कुर्वन्ति, परन्तु ज्ञानयोगस्य तत्त्वं ते न जानन्ति। आत्मानुभवपूर्वकं कर्मणि निष्ठाः न, अतः अकृत्स्नविदः। कर्मणा तस्य अभ्यर्चनं भवति इत्याकारकं भावं न जानन्ति। कर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। स्पष्टं वाक्यं खलु। अतः स्पष्टयति, न तु कृत्स्नविदः। कर्मयोगः ज्ञानयोगमेव साधयति। कर्मयोगः किं करोति? ज्ञानयोगमेव साधयति। ज्ञानयोगस्तु एकः आत्मावलोकनं साधयति। कर्मयोगस्य फलं किमिति चेत् ज्ञानयोगः। आत्मावलोकनं कथं भवति चेत् ज्ञानयोगेनैव, न तु कर्मणा। कर्म तत्र किमपि कार्याय न भवति। किमर्थं चेत् कर्म परित्यज इति तावत्पर्यन्तं गच्छन्ति। सन्यासमिति कृत्वा शिखा यज्ञोपवीतादि परित्यागमपि कृत्वा ज्ञाने निष्ठाः भवन्ति। किमर्थं चेत् सन्यासी एवञ्चेत् कर्म पूर्णरूपेण परित्यक्तं। कर्म पूर्णरूपेण परित्यक्तं चेत् शिखायज्ञोपवीतत्यागः अपि अभवत् चेत् ब्राह्मण्यमेव अपगतं। तदेव अपगतं चेत् अग्रे ज्ञानसिद्धिर्वा कथं भवति? कुर्वन्नपि ज्ञाने स्थिरः
स्पष्टरूपेण आत्मानुभवं न अवाप्तुं शक्नोति, एवञ्चेत् परिपूर्णरूपेण कर्म परित्यज्य आत्मानुभवम् अनुतिष्ठति चेत्, आत्मावलोकने निरतो भवति चेत् तदवलोकनं वा कथं स्यात्? अंगभावः एव नास्ति चेत् अंगिप्राप्तिर्भवति वा? न भवति। यानमेव परित्यज्य गम्यं स्थानम् अवाप्तव्यं चेत् भवितुमर्हति वा? न भवति। तत् परित्यक्तुं नार्हति। यतोहि कर्म इत्याकारकं तु एकं यानरूपं। यावत्पर्यन्तम् अयं कर्मदेहः भवति तावत्पर्यन्तम् अविनाभावेन तत् कर्म अनुष्ठेयमेव। परन्तु अनुतिष्ठमाने कर्मणि, अनुतिष्ठमाने कर्मणि आत्मावलोकन चतुरता भवेत्, आत्मानुभवशीलता भवेत्। अतः स्पष्टयति किं भवति? कर्मयोगः ज्ञानयोगप्रापकः, ज्ञानयोगः आत्मानुभवप्रापकः इत्येवं रूपेण पृथक् रूपेणैव तयोः फलं भावयन्ति। पृथक् अवलोकनं तत् भेदेन पृथक्त्वं वदन्तः ते न पंडिताः न कृत्स्नविदः, पूर्णज्ञानिनः न। अतः उभयोः यद् आत्मावलोकनैकफलयोः उभयोः फलं किमिति चेत् एकमेव। किं फलम्? आत्मावलोकनं। कर्मणा अपि आत्मावलोकनं, ज्ञानेनापि आत्मावलोकनम्। उभयोः फलं भिन्नं नास्ति। चिन्तयामः ज्ञानयोगः इति, न कर्मणि अपि ज्ञानं भवेत्। कर्मणि अपि आत्मानुभवरूपज्ञानं भवति चेदेव कर्म अपि पूर्णं भवति, अन्यथा तु न। अतः तयोः द्वयोः अपि फलं किमिति चेत् उभयोः फलम् एकमेव, आत्मावलोकनं। भवन्तः एक चैनल कर दिए। क्या चैनल कर दिए? कर्मयोगः, कर्मयोगेन ज्ञानयोगो भवति, ज्ञानयोगेन आत्मावलोकनमिति। एवं नास्ति। कर्मयोगः कर्मयोगसहितज्ञानयोगेनैव आत्मावलोकनं। केवलेन कर्मयोगेन आत्मावलोकनं न भवति, केवलेन ज्ञानयोगेन सर्वथा आत्मावलोकनं न भवति। इसलिए पहले बोल दिए कि ज्ञान योग से कर्मयोग ही श्रेय है। अकस्मात आत्मावलोकन नहीं हो रहा है तो भी चिंता नहीं करो, कर्म निष्ठया अनुतिष्ठस्व, तदानीं स्वतः एव ज्ञान सिद्धि भूत्वा परमपुरुषस्य अवाप्तिः भवति, आत्मावलोकनं भवति इत्यर्थः। अतः पृथक्त्वं ये वदन्ति ते न पंडिताः। ततः उभयोः आत्मावलोकनैकफलयोः एकफलत्वेन एकमपि आस्थितः तदेव फलं लभते। उभयोः आत्मावलोकनमेव फलम्, अतः एकमपि आस्थितः, कर्मयोगमेव आस्थितः अथवा ज्ञानयोगमेव आस्थितः, उभयमपि एकफलकमेव इति कृत्वा अतः सः एकमपि आस्थितः तदेव फलं लभते, नाम आत्मावलोकनरूपमेव फलं लभते। सम्यक् आस्थितः एकमपि उभयोः मध्ये एकमेव सम्यक् आस्थितः तदेव फलं लभते। एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। तदेव विवृणोति अग्रे कथम् एतत् उभयोर्मध्ये अन्यतर आश्रयणेन आत्मावलोकनरूपम् एकमेव फलं कथं लब्धं भवति इति चेत् तदग्रे उपपादयति यत्साङ्ख्यैः इत्यादिना। तदग्रिमे वर्गे आलोकयामः। जय श्री सहजा।